आदित्यकवचम्। अस्य श्री आदित्यकवचस्तोत्रमहामन्त्रस्य अगस्त्यो भगवान् ऋषिः, अनुष्टुप् छन्दः, आदित्यो देवता, श्रीं बीजं, णीं शक्तिः, सूं कीलकं। मम आदित्यप्रसादसिद्ध्यर्थे जपे विनियोगः। ध्यानं जपाकुसुमसङ्कासं द्विभुजं पद्महस्तकं सिन्दूराम्बरमाल्यं च रक्तगन्धानुलेपनं माणिक्यरत्नखचित सर्वाभरणभूषितं सप्तास्वरतवाहं तु मेरुं चैव प्रदक्षिणं देवासुरवरैर्वन्द्यं गृणिभिः परिसेवितं ध्यायेत् पठेत् सुवर्णाभं सूर्यस्य कवचं मुदा। गृणिः पातु शिरोदेशे सूर्यः पातु ललाटकम् आदित्यो लोचने पातु श्रुती पातु दिवाकरः। घ्राणं पातु सदा भानुः मुखं पातु सदा रविः जिह्वां पातु जगन्नेत्रः कण्ठं पातु विभावसुः। स्कन्दौ ग्रहपतिः पातु भुजौ पातु प्रभाकरः करावब्जकरः पातु हृदयं पातु नभोमणिः। द्वादशात्मा कटिं पातु सविता पातु शक्तिनी ऊरू पातु सुरश्रेष्ठो जानुनी पातु भास्करः। जङ्घे मे पातु मार्ताण्डो गुल्फौ पातु त्विषां पतिः पादौ दिनमणिः पातु पातु मित्रोऽखिलं वपुः। आदित्यकवचं पुण्यमभेद्यं वज्रसन्निभं सर्वरोगभयादिभ्यो मुच्यते नात्र संशयः। संवत्सरमुपासित्वा साम्राज्यपदवीं लभेत् अशेषरोगशान्त्यर्थं ध्यायेदादित्यमण्डलम्। अनेकरत्नसंयुक्तं स्वर्णमाणिक्यभूषणं कल्पवृक्षसमाकीर्णं कदम्बकुसुमप्रियं सिन्दूरवर्णाय सुमण्डलाय सुवर्णरत्नाभरणाय तुभ्यं पद्मादिनेत्रे च सुपङ्कजाय ब्रह्मेन्द्रनारायणशङ्कराय संरक्तचूर्णं ससुवर्णतोयं सकुङ्कुमाभं सकुशं सपुष्पं प्रदत्तमाधाय च हेमपात्रे प्रशस्तनाथं भगवन् प्रसीद। इति आदित्यकवचं सम्पूर्णम्।